ब्रह्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सुः मम कः पाण्डवाश्चैव किम कुर्वत संजय दृष्ट्वा तु पाण्डवानीकं यूढं दुर्योधनस्नदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डवपुत्राणाम् आचार्यमहतीं च मूं यूढां दुःपदपुत्रेण तव शिष्येण धीमता अत्र शूरमहेश्वास भीमार्जुनसमायुधि युयुद्धानो विराटश्च द्रुपदश्च महारथाः दुष्टकेतुश्चैकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तीभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्ता उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः दुष्टकेत् अस्माकं तु विशिष्टाये तान्युभोधद्विजोत्तम नायका मम सैन्यस्य संज्ञर्थां तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपाश्च समितिञ्जयः अश्वत्थामविकर्णश्च सौमदत्तिस्तदैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदा अपर्याप्तं तदस्माकं मनं भीष्माभिरक्षितं पर्याप्तं द्विधमेतेषां बलं भीष्माभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिता कैर्मया भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सन्ननयनहर्षं कुरुरुद्धपितामहः सिंहनादं विनद्योच्चै शङ्खां नन्मा प्रतापवान् ततश्शङ्खाश्च वीर्यश्च प्रणवानकगोमुखाः सहसैवाभ्यहन्यन्त स च दस्तुमुलोभवत् ततश्वेतेर्हये युक्ते महत्सन्ननये स्थितौ माधवाः पाण्डवाश्चैव किम कुर्वत सन् दिव्यौ शङ्खौ प्रदन्मतुः देवदत्तं धनञ्जयः पौनो महाशङ्खं भीमकर्मरुकोदरः अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलसहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथाः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः नृपदो द्रौपदेयाश्च सर्वशः पृथ्वीपते सेनयोरुसौभद्रश्च महाबाहौ शङ्खां दद्मौ पृथक् पृथक् सघोषो धातृराष्ट्राणाम् हृदयानि व्रदारयत्नभश्च पृथ्वीं चैव तमलोयननादयन् अथ व्यवस्थितान् दृष्ट्वा धातुरराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते अनुरुद्धं पाण्डवः ऋषिकेशं तदा वाक्यमिदमाहामहीपते सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युदा यावदेतान्निरीक्षेऽहं योधुकामनुवस्थितान् कर्मया सह योद्धव्यमस्मिन् रणसमुद्यमे योत्समानान् वेक्षेऽहं यत्तेऽत्र समागताः धातृराष्ट्रस्य दुर्बुद्धेर्युद्धेत्प्रियचिकीर्षवः एवमुक्तो ऋषिकेशो गुडाकेशेन भारतसेनयोरुभयोर्मध्ये
स्थापयित्रारथोत्तमं भीष्मद्रोण प्रमुखतः सर्वेषां चमीक्षितां वाचपतपश्यतां समवेतान् करोनिति तत्र पश्यथितान् पार्थनत्र पितृमहान् आचार्यान् मातुलान् भ्रात्वन् पुत्रान् पौत्रान् च किंस्तथा शशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय शीतोष्ण सर्वान् बन्धूनवस्थितान् कृपयात्परयाविष्टो विषीदन्निनमब्रवीत् दृष्ट्वे मम स्वजनं कृष्ण युत्सुं समुपस्थितम् सीदन्तीव मगात्राणि मुखं च परिशिष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसृति हस्तात्तैव परिदह्यते न च शक्ञं नमस्तातं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो न पश्यामि अत्वा स्वर्णमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगे जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगं सुखानि च तैमेव स्थिता युद्धे प्राणास्तक्ष्मधनानि च आचार्य पितुरः पुत्रास्तथैव च पितामहः मातुलाः शशुराः पुत्रा पुत्रशाल्या सम्बन्धि कृपया एतान् नहन्तुमिच्छामि ह्यतोपि मनुसूदन अपि त्रैलोक्ये राज्यस्य हेतोः किं न मयि कृते निहत्यधाधरराष्ट्रन्नः